सौराष्ट्रे च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां तु, तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमेतटे मालये तु केदारं स्मेषं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथं च श्रेशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरम् ल्यां मैदनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं गुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं विनश्यते सौराष्ट्रे सोमनाथं च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं विश्वेशञ्च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातभटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सो सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्यां मैध्यनाथञ्च डा भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारम् च शिवालये एतानि ज्योतिर्लिङ्गानि सायं पठे नरः सप्तजन्मकृतं पापं हरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषेणे मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि समयं प्रातपटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्च डा भीमशङ्करं सेतुबन्धे तु, तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं पुष्पेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्त पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओङ्कारं मलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं पठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च श्रीशैले मल्लिकार्जुनम् महाकालं ओङ्कारं मलेश्वरम् परल्या मेधनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु, तु केदारं गुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालमोङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्चडाकिन्यां भीमशङ्करं सेतुपन्थेतुरामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे च शेषेणे मल्लिकार्जुनम् उज्जैन्यामहाकालं ॐकाल ल्यां वैद्यनाथं झडाकिन्यां भीमशङ्करं सेतुबन्धेतु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्च डाकिन्यां भीमशङ्करं रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालयेतुकेदारं खुष्मेशिञ्च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्राथपटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्च डा भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्च डाकिन्यां भीमशङ्करं ते तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं क्रीष्मीशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्त पापं मरणेन विनश्यते सौभ्राष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्याम् तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदानं विश्वेशञ्च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सो सोमनाथञ्च शेषैले शे मल्लिकार्जुनम् उज्जैन्यां महाकालं परल्यां वैद्यनाथं चडाकिन्यां भीमशङ्करं सेतुबन्धे तु, तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमेतटे हिमालये तु केदारं कुस्मैशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजनकृतं पापं मरणेन विनश्यते सौराष्ट्रे च शेशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्यां मैदनाथं च डाकिन्यां सेतुबन्धेतु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं गुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथं च शेषेते मल्लिकार्जुनम् उज्जैन्यां महाकालं कारं मलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु, तु रामेशं नागेशं दारुकावले वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातभटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओंकारं मलेश्वरं परल्यां मैध्यनाथञ्च डाकिन्यां भीमशङ्करं सेतुबन्धेतुरामेशं नागेशं दारु ं तु विश्वेशं त्र्यम्बकं गोतमीतटे हिमालये तु केदारं गुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातभटे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथं च शेषैले शे मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश ैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि समयं प्रातः पठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे च शेषेले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्यां च डाकिन्यां भीमशङ्करं सेतुबन्धेतुरामेशं नागेशं दारुकाव्य वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं पुष्पेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं पठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषेले शे मल्लिकार्जुनम् उज्जैन्यं महाकालम् ॐकार ल्यां च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने। वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातकठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेशैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं परल्या मेधनाथञ्च डाकिन्यां भीमशङ्करं रामेशं नागेशं दारु वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं गुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं हरणेन विनश्यते सौराष्ट्रे सोमनाथं च शेषैले मल्लिकार्जुनम् उज्जैन्यामहाकाल ॐकारं मलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालम् ओङ्कारं मलेश्वरं वरल्यां मैद्यनाथं झाकिन्यां सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्थे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्राथपटे नरः सप्त पापं मरणेन विनश्यति सौराष्ट्रे सोमनाथञ्च शेषैले मल्लिकार्जुनम् उज्जैन्यां महाकालं ओङ्कारं मलेश्वरं परल्यां च डाकिन्यां भीमशङ्करं सेतुभन्थे तु रामेशं नागेशं दारुकावने वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं खुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्तजन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे सोमनाथञ्च सो शेषैले मल्लिकार्जुनम् उज्जैन्यामहाकालम् ओङ्कारं मलेश्वरं परल्यां वैद्यनाथञ्च डाकिन्यां भे जे रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकङ्गौतमीतटे हिमालये तु केदारं कुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठे नरः सप्त जन्मकृतं पापं मरणेन विनश्यते सौराष्ट्रे उज्जैन्यामहाकालं ओङ्कारं मलेश्वरं परल्यां वैद्यनाथं झडाकिन्यां सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं उष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सा जन्म पापं मरणेन विनश्यते